नाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। कुत्र स्मः वयम्? 1786 एवमस्ति, रैट्। एवं कुत्र यथा तथा गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति सूत्रम् अस्माकं चलति स्म। 1788 1788 19 1788 सत्यम्। रध्वादिभ्य इमनिच्वा रऋतो हलादिर्लघोः टेः। तदनन्तरं पुनः किं सूत्रं? सख्युः यः तदभवद् वा? सख्युः यः अभवद् न? तत्र एक पेज् लुप्तमस्ति वा? ओ तत्र आमां नास्ति सत्यं न? तत्र एक पेज् लुप्तमस्ति इति मन्ये। अन्यसूत्राणि किं कुत्र गतं तत्? प्रध्वादिभ्य इमनिच्वा तदभवद्। र ऋतो हलादिर्लघोः अभवद्। टेः इति आरब्धव्यं। टेः इति दृश्यते, तदनन्तरं साक्षात् एतत् दृश्यते। पश्यतु, तर्हि अहं कथं ह्यः पाठितवान्? न दर्शितवान् आसीत् वा? अहं न जानामि, अहं तु पुस्तकमेव गच्छामि। कुत्र गतं रे? साक्षात् सख्युः इति तत्र दृश्यते। तस्मात् प्राक्तनमेव प्रचलति प्रकरणं, यथा तथा अन्य यथा पेजस् न दृश्यते। डिलीट् अभवत् वा? तथा भवति वा? स्यात् प्रायः। इदानीं तु 1789 इति। अस्तु, चिन्ता नास्ति। भवतां हस्ते पुस्तकम् अस्ति खलु सर्वेषाम्? इदानीं अहं न जानामि तत् कथम् इति न जानामि। डिलीट् तु न भवति, एवं मध्ये डिलीट् कुत्र भवति? परन्तु ह्यः अहम् एतत् सर्वं दर्शितवान् आसम्। एवं रात्रौ कुत्र गतम् एतत् सर्वं? 5-6 पेजस् एवमेव गतम्। अस्तु, अहमेवं वदामि, भवतां पुस्तकं पश्यन्तु भवन्तः, अथवा भवतां हस्ते अस्ति वा तत्? भवतां स्क्रीन् मध्ये दृश्यते वा? अस्ति वा अन्यसूत्राणि? अथवा एवमेव अस्ति वा भवतामपि हस्ते? पश्यामि। एतत् अहं प्रेषितवान् अस्मि खलु, तत्र भवतां पुस्तकेपि एवमेव अस्ति वा? पुस्तके न, PDF मध्ये। यदि निरञ्जन भवतां पुस्तके अस्ति चेत् भवान् स्क्रीन् शेर् करोतु। अन्यथा मास्तु, अहं वदामि, तावत् बहु किमपि नास्ति। चलतु, अहं वदामि, त्यजतु। भवन्तः पुस्तकं पश्यन्तु। सर्वेषां हस्ते पुस्तकम् अस्ति खलु? किमस्ति वा भवतां PDF मध्ये? नास्ति खलु? नास्ति न? परन्तु अहं कथं पुनः ह्यः उक्तवान् एतत् सर्वम्?
अस्तु अहं चिन्तयामि गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति सूत्रं वयं ह्यः दृष्टवन्तः। अद्य वयं पुस्तकं विना पठामः। अन्येषां सर्वेषां हस्ते तद् कापी अस्ति इति मन्ये, अन्यथा कौमुदी नास्ति चेत् पश्यतु भवन्तः। इदानीम् अहम् इदानीम् अस्मिन् समये किमपि कर्तुं न शक्नोमि, अन्यथा एतद् कोऽपि अन्यथा किं करणीयं भवति, भवतां पुस्तकात् एकं कापी कृत्वा प्रेषणीयं भवति। अत्र किं वदामि, स्क्रीन् शेरिङ्ग्, तत्र स्क्रीन् शेरिङ्ग् वा वाट्सप् मध्ये तदा ग्रूप् गणे तत्र यानि ये पेजस् न सन्ति तत् प्रेषयति चेत् अन्ये द्रष्टुं शक्नुवन्ति, अन्यथा एवमेव अन्येषां कापि प्रतिक्रिया नास्ति इत्युक्ते अहं न जानामि भवन्तः अन्ये किं चिन्तयन्ति इति। अस्तु न जानामि अन्येषु तर्हि गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति सूत्रं तत्र किमस्ति, जडस्य कर्म भावो वा जाड्यम् एतत् सर्वम् अहं ह्यः उक्तवान्। मूढस्य भावः कर्म वा मौढ्यं, ब्राह्मणस्य भावः ब्राह्मण्यम् इति तत्सर्वं ब्राह्मणस्य भावः ब्राह्मण्यम् इति सर्वम् उक्तवान्। अर्हतो नुञ्च इति तत्र एकं वार्तिकम्, अर्हतो नुञ्च इति एकं वार्तिकमस्ति। तत्र किमस्ति, अर्हतो नुञ्च इति वार्तिके तत्र तत्र नुमागमः अपि भवति इत्यर्थः। तत्र अर्हतः भावः कर्म वा इत्यर्थे तत्र किं भवति, अर्हन् शब्दात् शन्य स्यात् प्रकृतेः नुम् च इत्यर्थः। तत्र एवम् अस्ति, अर्हन् शब्दात् किं भवति, अर्हन् शब्दात् शन्य स्यात् प्रकृतेः नुम् स्यात् इत्यर्थः। परन्तु मम किञ्चित् उत्साहः न्यूनः जातः। तत्र तद् टेक्स्ट् भवताम् हस्ते, भवन्तः किमर्थम् अन्ये किमपि न वदन्ति, भवताम् हस्ते पुस्तकम् अस्ति वा न वा, किमपि आन् कृत्वा स्थापितवन्तः इव दृश्यते मम। किं भो अन्ये कृपया वदन्तु, भवताम् हस्ते टेक्स्ट् अस्ति वा न वा? अस्ति अस्ति सर्वेषाम् हस्ते पुस्तकम् अस्ति वा? आमां मम समीपे अस्ति। एवम् एवं, लघु टेक्स्ट् कस्य हस्ते नास्ति, कस्य हस्ते पुस्तकं नास्ति? अन्ये ओन् कृत्वा स्थापयित्वा कुत्रापि गतवन्तः, निद्रां कुर्वन्ति। अस्ति पुस्तकम् अस्ति महोदय। एवं यदि कस्यापि हस्ते नास्ति चेत् तत् पेज् द्वयम् अहं वाट्सप् कृतवान् अस्मि, भवन्तः द्रष्टुं शक्नुवन्ति यदि कोऽपि इच्छति चेत्। अहं कुर्वन् अस्मि। कियत्पर्यन्तम् अत्र नास्ति टेक्स्ट् मध्ये, सख्युः भावः इति पर्यन्तं नास्ति। अस्तु अस्ति मम पुस्तके अस्तु पश्यामः। रैट्, इदानीं मम चिन्ता नास्ति। इदानीं भवतां सर्वेषां हस्ते तत्र आगतमस्ति। यदि यस्य हस्ते पुस्तकं नास्ति ते वाट्सप् मध्ये पश्यन्तु, तत्र तद् आगतमस्ति तानि पुटानि। गुड्, अस्तु। तत्र विषयः एवमस्ति, भवन्तः पश्यन्तु। तत्र किं भवति, किम् उक्तं तत्र, अर्हन् इति शब्दात् किं भवति,
अर्हतः भावे कर्मणि च इति अर्हतः भावः कर्म वा आर्हन्त्यम् इत्यत्र अर्हन् इति शब्दः अर्हत् इति शब्दः अर्हत् शब्दात् शन्यप्रत्ययः स्यात् प्रकृतेः नुमागमः अपि स्यात् प्रकृतेः इत्युक्ते तत्र अर्हत् इति प्रकृतेः तेन कारणेन किं भवति तत्र कथं रूपं भवति अर्हत् इति शब्दः अर्हत् इति शब्दात् किं भवति अर्हत् शब्दात् शन्यप्रत्ययः नुमागमः तर्हि अर्ह नुमागमः चेत् मिदचो अन्त्यात् परः इति अर्हन् त या अर्हन् त या अर्हन् यता इति स्थिते अर्हन्त्य इति रूपं भवति अर्हन्त्यम् इति भवति अर्हन्त्यम् इति रूपं भवति तत्र अर्हन्त्यम् इति रूपं भवति तत्र अर्हतः भावः अर्हन् तर्हि स्पष्टम् आदिवृद्धिः भवति आर्हन्त्यम् इति भवति शन्यप्रत्ययः भवति इति तत्र आर्हन्त्यम् इति भवति भवान् तत् कृतवान् चेत् अहमपि पश्यामि एकनिमेषः महोदय तत्र तदेव पीडीएफ मध्ये अस्ति परन्तु तस्य प्राक् अस्ति डबल जातः तत् एवं वा टेः सूत्रमस्ति वा तत् डबल जातः तस्यैव पीडीएफ मध्ये अस्ति इदानीं मम स्क्रीन् दृश्यते वा हा दृश्यते ओ सत्यं राइट अहं वाट्सप् अपि ओपन् कृतवान् तर्हि अहं प्रेषितवान् आसं खलु वीडियो कारण मम लैपटॉप मध्ये वाट्सप् अपि कृत्वा स्थापितवान् अस्मि तेन कारणेन अस्तु तर्हि आर्हन्त्यम् इति रूपं भवति आर्हन्त्यम् इति अस्तु आर्हन्त्यम् इति रूपं भवति शञ् अस्ति इति कृत्वा स्त्रीलिङ्गे तु आर्हन्ति इति षिद्गौरादिभ्यः ब्राह्मणादिः आकृतिगणः अस्तु अग्रे गच्छामः किमस्ति अग्रिमम् यद् बहु कन्फ्यूसिङ्ग् अस्ति एतत् अभवत् इदानीं पुनः किम् आवश्यकम् अस्ति अस्माकम् एतत्तु आगतमस्ति पूर्वं पठितम् अस्माभिः तदेव पुनः आयाति नास्ति भो कुत्र अस्ति अस्ति महोदय डबल जातः टेः इति सूत्रमस्ति अत्यस्य प्राक् अस्ति न यथा तथा यथा पुरयोः पर्यायेण इति सूत्रं कुत्र अस्ति अस्ति उपरि अस्ति एवं वा आम् तदर्हं तस्य भावस्त्वतलौ आचत्वात् न पूर्वाद् न पूर्वाद् तदपि अभवत् पृथ्व्यादिभ्यः मनिच्वा टेः इत्यस्य अर्थः अस्ति अभवत् अस्तु वर्णदृढादिभ्यः शञ्च गुणवचन ब्राह्मणादिभ्यः कर्मणि च अभवत्
इदानीम् अर्हन्ति इति पर्यन्तम् अभवत् एतावत् पर्यन्तम् आगतं रैट् इदानीम् अग्रिमं सूत्रं किमस्ति यथा तथा हा यथा अच्छा एतत् पुनः डबल् अस्ति एतत् डबल् अस्ति एतत् डबल् अस्ति किं पश्यतु एतत् डबल् आगतं पृथिव्यादियोट्टेः परन्तु तदनन्तरं पश्यतु कुत्र अस्ति सूत्रं यथा तथा यथा पुरयोः पर्यायेण इति सूत्रम् अस्माभिः द्रष्टव्यं तत् सूत्रं नास्ति तत् नास्ति आमां तदेव अहम् उक्तवान् आम् अस्तु एतदस्ति परन्तु एतद् अधिकम् एतत् कर्तुम् एतदस्ति न दृश्यते वा एतत् हा दृश्यते एकस्य लघु अस्ति बहु लघु अस्ति झूम् करोतु कृतम् यथा तथा पुरयोः पर्यायेण इति अग्रिमं सूत्रम् यथा तथा पुरयोः पर्यायेण इति दृश्यते यथा तथा पुरयोः पर्यायेण इत्यत्र किं भवति नञः परयोः एतयोः पूर्वोत्तरपदयोः पर्यायेण आदेः अचः वृद्धिः नितादौ इति सप्तमाध्यायस्य तृतीयपादस्य सूत्रमेतत् तत्र किं वदति यदा तथा इति शब्दः अनन्तरं यथा पुर इति शब्दः इति शब्दद्वयम् अनन्तरम् एताभ्यां शब्दाभ्यां पुरतः यदि नञ् भवति तर्हि किं भवति नञ् ततः उत्तरवर्ती यथा तथा यथा पुरशब्दः भवति चेत् तस्य पूर्वपदस्य उत्तरपदस्य च पर्यायेण वृद्धिः भवति अचः वृद्धिः भवति नितादौ प्रत्यये परे पर्यायेण इत्युक्ते यदि पूर्वपदे यदि भवति चेत् उत्तरपदे न भवति उत्तरपदे भवति चेत् पूर्वपदे आदिवृद्धिः न भवति इति पर्यायरूपेण इत्यर्थः तत्र नञः तत् ज्ञातं खलु इदानीं नञः किं भवति नञः परयोः नञ् पूर्वं यदा अयथा तथा अथवा अयथा पुर इत्यत्र किं भवति एतयोः पूर्वोत्तरपदयोः पूर्वपदम् उत्तरपदं पर्यायेण आदेः अचः वृद्धिः स्यात् पर्यायरूपेण भवति इत्युक्ते यदि पूर्वपदस्य आदिवृद्धिः भवति चेत् उत्तरपदस्य आदिवृद्धिः न भवति उत्तरपदस्य आदिवृद्धिः भवति चेत् पूर्वपदस्य आदिवृद्धिः न भवति इति पर्यायेण भवति अस्तु तर्हि तत्र किं किमस्ति तत्र पश्यतु अयथा तथा भावः आयथा तथ्यम् इति रूपं भवति आयथा तथ्यम् इत्यपि रूपं भवति अयाधा तथ्यम् इत्यपि रूपं भवति तत्र पश्यतु उदाहरणं किमस्ति यथा तथम् इत्युक्ते सम्यक् भवति इत्यर्थः यथा तथम् इति प्रयोगः यथा तथ्यम् इति प्रयोगः अयथा तथा भावः अव्ययमस्ति अयथा तथा भावः अयथा तथा शब्दात् शञ् प्रत्ययः भवति इत्युक्ते एकवारं नञः वृद्धिः भवति अपरत्र यथा तथम् इत्यस्य वृद्धिः भवति तर्हि आयथातथ्यम् इत्यपि रूपं भवति अयाथातथ्यम् इत्यपि रूपं भवति नञः भवति चेत् पूर्वपदं नञ् अस्ति चेत् अकारस्य वृद्धिः भवति अकारस्य वृद्धिः भवति चेत् किं रूपं भवति आ यथा तथ्यम् इति भवति
आयथा तथ्यं शङ् विषये भवन्तः जानन्ति तदहं विवरणं न करिष्यामि तत् पूर्वपदस्य वृद्धिः भवति चेत् आयथा तथ्यम् उत्तरपदस्य वृद्धिः भवति चेत् अयाथा तथ्यम् इति रूपम् अयाथा तथ्यम् इति रूपम् एवमेवं आ यथा पुर्यम् अ याधापुर्यम् इति रूपद्वयम् यथापुरशब्दः यथापुरशब्दः एवं शब्दद्वयम् यथापुरशब्दात् शञि पूर्वपदस्य आदिवृद्धिः अनन्तरम् उत्तरपदस्य आदिवृद्धिः तर्हि एवं रूपद्वयं भवति तत्र निपातनमस्ति यथा तथा इति निपातनम् एतद्वयमपि तथैव अस्ति अस्तु तर्हि वयम् अग्रे गच्छामः आपादसमाप्तेः भावकर्माधिकारः इति उक्तम् अर्थात् इतः परं तत्र एवमस्ति आभावकर्मसमाप्तेः अष्टाध्यायी क्रमानुसारं पञ्चमाध्यायस्य प्रथमपादस्य अवशिष्टसूत्राणि यानि सन्ति तानि सर्वाणि भावकर्माधिकारः अस्ति इति तत्र उक्तवान् सः आपादसमाप्तेः इदानीं वयं कुत्र स्मः इदानीम् अन्तिमं वयं दृष्टवन्तः किं सूत्रमासीत् 5.1.124 तर्हि इतोपि यानि सूत्राणि अवशिष्टानि सन्ति अस्मिन् पादे प्रथमपादे तानि सर्वाणि अपि किं भवति भावकर्माधिकाराः इति भवन्ति तत्र तेषां भावकर्मणः अधिकारः भवति इति उक्तम् इदानीम् एकं वार्तिकं चतुर्वर्णादीनां स्वार्थम् उपसंख्यानम् चतुर्वर्णादीनां स्वार्थम् उपसंख्यानम् चतुर्वर्णादीनां स्वार्थम् उपसंख्यानम् तत्र किमस्ति तत्र वार्तिकमस्ति चतुर्वर्णादीनाम् इति चतुर्वर्णादिभ्यः स्वार्थे शञ्प्रत्ययस्य उपसंख्यानं कर्तव्यम् इति वार्तिकस्य अर्थः तत्र अस्ति चतुर्वर्णादिभ्यः स्वार्थे शञः उपसंख्यानम् इत्यर्थः चतुर्वर्णादिभ्यः इति गणः अस्ति तत्र केचन शब्दाः सन्ति स्वार्थे भवति तत्र विशेषार्थः नास्ति स्वार्थे भवति यदा उदाहरणं तत्र चत्वारः वर्णाः इत्यर्थे चातुर्वर्ण्यम् इति शब्दः चत्वारः वर्णाः एव इति विग्रहम् तस्मिन् अर्थे चतुर्वर्णशब्दात् शञ्प्रत्ययः चतुर्वर्णशब्दात् शञ्प्रत्यये सति आदिवृद्धि इत्यादिकं भूत्वा चातुर्वर्ण्यम् इति रूपं भवति चातुर्वर्ण्यम् तर्हि तत्र शञ्प्रत्ययस्य भावार्थः वा कर्मार्थः वा नास्ति तत्र किमस्ति स्वार्थः अस्ति केवलं चत्वारः वर्णाः एव इत्यर्थे चातुर्वर्ण्यम् इति शब्दः पुनः किमस्ति चातुर्वर्ण्यम् अभवत् एवमेवम् अन्येपि केचन शब्दाः भवन्ति यद् पश्यतु चातुराश्रम्यम् इति शब्दः चातुराश्रम्यम् इत्युक्ते चत्वारः आश्रमाः एव चतुराश्रमशब्दस्य तस्मात् तस्मिन् स्वार्थे किं रूपं भवति चातुराश्रम्यम् चतुराश्रमशब्दात् शञ्प्रत्यये चातुराश्रम्यम् त्रयस्वर्यम्
त्रैस्वर्यं त्रयः स्वराः एव संगीते अस्ति खलु सा पा सा त्रयः स्वराः एव इत्यर्थे त्रिस्वरशब्दात् ईषण्यप्रत्यये त्रैस्वर्यम् इति रूपं त्रैस्वर्यम् षाड्गुण्यम् इति रूपं षाड्गुण्यम् षाड्गुण्यं षड् गुणाः एव इत्यर्थे षड्गुणशब्दात् षाड्गुण्यशब्दः एवं पुनः किमस्ति षाड्गुण्यं सैन्यम् इति शब्दः अस्ति तत्र सेना एव इत्यर्थे सैन्यं सेना एव सेना सैन्यं स्वार्थे अस्ति सेना एव सैन्यं सान्निध्यं सन्निधि सन्निधि एव सान्निध्यं सन्निधि एव सान्निध्यं स्वार्थे समीपमेव सामीप्यम् उपमा एव औपम्यम् उपमा एव औपम्यम् त्रिलोक एव त्रैलोक्यम् त्रिलोक एव त्रैलोक्यम् त्रयो लोकाः एव त्रिलोक शब्दः तस्मात् त्रैलोक्यम् इत्यादि औपम्यं त्रैलोक्यम् इत्यादि सर्वे वेदाः सर्ववेदाः तान् अधीते इति सर्ववेदः इति शब्दः तत्र सर्वादे इति वार्तिकेण तस्य प्रत्ययस्य लुक् लोपः भवति सर्वे वेदाः सर्ववेदाः सर्ववेदादिभ्यः स्वार्थे इति अस्ति तत्र किं भवति सर्ववेदादिभ्यः स्वार्थे इति तेन वार्तिकेन सर्ववेद्यः सर्ववेदाः पूर्वकाल इति सूत्रं पूर्वम् आगतमस्ति तेन सूत्रेण तत्र समासः भवति अस्तु तत्र सर्वं पूर्वोक्तविषयः स एव सार्ववेद्यः अग्रिमं गणसूत्रम् एकं पश्यतु चतुर्वेदस्य उभयपदवृद्धिश्च चतुर्वेदशब्दः चतुरः वेदान् अधीते इति चतुर्वेदः चतुरः वेदान् अधीते इति चतुर्वेदशब्दः तस्मात् शन्यप्रत्ययः भवति तर्हि चातुर्वैद्यः इति प्रयोगः भवति चातुर्वैद्यः उभयपदवृद्धिः भवति शन्यप्रत्ययः चतुर्वेदशब्दः शन्यप्रत्ययः उभयपदवृद्धिः तर्हि चतुर इति चातुर् भवति वेद इति वैद्य चातुर्वैद्य इति प्रयोगः भवति चतुर्विद्यस्य इति पाठान्तरम् एवं पाठभेदः अपि अस्ति तत्र चतुर्विद्यस्य चतुर्विद्य एव चातुर्वैद्यः समानार्थे चतुर्विद्य एव चातुर्वैद्यः इति तावत्पर्यन्तम् एवं गणवार्तिकानि गणसूत्रादि वार्तिकानि समाप्य अग्रिमं सूत्रं प्रति वयं गच्छामः एतदपि समाप्तम् आम् स्थेनाद्यन्नलोपश्च इति अग्रिमं सूत्रम् स्थेनाद्यन्नलोपश्च स्थेनाद् स्थेनाद् यत् स्थेनाद् यत् स्थेनाद्यत् नलोपः च स्थेनाद्यन्नलोपश्च इति पदच्छेदः स्थेनात् यत् नलोपः च इति पदच्छेदः
न इति सङ्घातग्रहणं तत्र कर्मणि इति अनुवर्तते तस्य भावस्तुतलौ इति तत्र अनुवर्तते तर्हि एतस्य अनुवृत्त्या सह तत्र किं भवति स्तेन शब्दात् षष्ट्यन्तात् भावे कर्मणि च अर्थे यत् स्यात् इत्यर्थः मनोरमायां सूत्रार्थः दत्तः अस्ति तत्र स्तेन शब्दात् षष्ट्यन्तात् भावे कर्मणि च